चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवो चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवो नम्राणां नयनाध्वसीमसुशर चन्द्रातपोपक्रमाः नम्राणां नयनाध्वसीमसुशर चन्द्रातपोपक्रमाः संसाराख्यसरोरुहा करखली कारे तुषारोत्कराः संसाराख्यसरोरुहा करखली कारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाकुराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाकुराः चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवो नम्राणां नयनाध्वसीमसुशर चन्द्रातपोपक्रमाः संसाराख्यसरोरुहा करखली कारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाकुराः कर्मौघाख्यतमकचकचिकरान् कामाक्षि सञ्चिन्तये कर्मौघाख्यतमकचकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्धोषणचातुरीमिवतिरः कर्तुं परिष्कुर्वते द्वेषोद्धोषणचातुरीमिवतिरः कर्तुं परिष्कुर्वते कर्मौघाख्यतमकचकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्धोषणचातुरीमिवतिरः कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरम् ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः
पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागमा कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागमा व्याख्या शिक्षणदीक्षितेन विदुषा अक्षीणलक्ष्मीपुषा व्याख्या शिक्षणदीक्षितेन विदुषा अक्षीणलक्ष्मीपुषा कामाक्षिस्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कामाक्षिस्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण मां कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण मां कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागमा व्याख्या शिक्षणदीक्षितेन विदुषा अक्षीणलक्ष्मीपुषा कामाक्षिस्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण मां त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बकश्चन नूतनः प्रचलितो नैषाकरश्रीकरः बिम्बकश्चन नूतनः प्रचलितो नैषाकरश्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्वो कोऽपि विडम्बगेव कुहना मल्लीमतल्लीरुचः बिभ्वो कोऽपि विडम्बगेव कुहना मल्लीमतल्लीरुचः त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बकश्चन नूतनः प्रचलितो नैषाकरश्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्वो कोऽपि विडम्बगेव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमहः सम्पर्कतप्तमिलत् दुष्कर्मार्कनिसर्गकर्कशमहः सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथा अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथा आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति दुष्कर्मार्कनिसर्गकर्कशमहः सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथा आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति
नम्राणां नगराजशेखरसुते नाकालयानां पुरः नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधारा किरन् कामाक्षि त्वरया विपत्प्रशमने कारुण्यधारा किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहासयेव तनुते नाथे सुधाशीतलः नासीरे मृदुहासयेव तनुते नाथे सुधाशीतलः नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधारा किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहासयेव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः कामाक्षि प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितं यं द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितं स्मेरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना स्मेरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना कामाक्षि प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितं स्मेरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धै द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मुग्धै द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धै द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम्
ज्योत्स्ना कान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् ज्योत्स्ना कान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहम् हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् ज्योत्स्ना कान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुं तु देनरभसाद् आस्वाद्यमानेन वा मानग्रन्थिविधुं तु देनरभसाद् आस्वाद्यमानेन वा प्रेमाडम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् प्रेमाडम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिका मुहुरिमाम् उन्मीलनं जग्मुषी आलोक्य स्मितचन्द्रिका मुहुरिमाम् उन्मीलनं जग्मुषी चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः मानग्रन्थिविधुं तु देनरभसाद् आस्वाद्यमानेन वा प्रेमाडम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिका मुहुरिमाम् उन्मीलनं जग्मुषी चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षिस्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् कामाक्षिस्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष विकर्षति प्रसुमरान् उद्धामया शुण्डया ऊर्ध्वं वीक्ष विकर्षति प्रसुमरान् उद्धामया शुण्डया सूनुस्ते बिसशङ्कया शुकुहना दन्ताबलग्रामणीः सूनुस्ते बिसशङ्कया शुकुहना दन्ताबलग्रामणीः कामाक्षिस्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष विकर्षति प्रसुमरान् उद्धामया शुण्डया सूनुस्ते बिसशङ्कया शुकुहना दन्ताबलग्रामणीः गाढाश्लेषविमर्धसम्भ्रमवशात् उद्धाममुक्ता गुण
गाढाश्लेषविमर्धसम्भ्रमवशात् उद्धाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मेघेन तु कामकोटिहृदये स्वच्छा स्मिता शुच्छटा सा मेघेन तु कामकोटिहृदये स्वच्छा स्मिता शुच्छटा गाढाश्लेषविमर्धसम्भ्रमवशात् उद्धाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मेघेन तु कामकोटिहृदये स्वच्छा स्मिता शुच्छटा मन्दारे तव मन्थरस्मितरुचो मात्सर्यमालोक्यते मन्दारे तव मन्थरस्मितरुचो मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रेषु द्युतिमञ्जरीषु च महान् द्वेषाकुरो दृश्यते चान्द्रेषु द्युतिमञ्जरीषु च महान् द्वेषाकुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् मन्दारे तव मन्थरस्मितरुचो मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रेषु द्युतिमञ्जरीषु च महान् द्वेषाकुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते।